देवीं वाचमदयन्तदेवातां विश्वरूपाः पशवो वदन्ति सानो इन्द्रेशमोक्षं द्वानाधेनर्वागस्मात् कुबल्तदयो अयं मुहूर्तः सुमुहूर्तोऽस्तु सुमुहूर्तकाले सूर्यादीनां नवानां ग्रहाणाम् अत्यन्त आनुकूल्यतावलसिद्धिरस्तु ॐ यशिवो नाम रूपाभ्यां या देवी सर्वमङ्गलः तयोः सुन्दरनात्मसां सर्वदा विजयमङ्गलो अद्यपूर्वसङ्कल्पप्रकारेण श्रीमान् श्रीमतः ओम केशवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविंदाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः शंकरजनाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः दाभ्याय नमः नारसिंहाय नमः अच्युताय नमः अद्यपूर्वसङ्कल्पप्रकारेण श्रीमान् श्रीमते जमानस्याय गोत्रोद्भवस्याः अच्युतगोत्रोद्भवस्याः ओम आश्लेष नक्षत्रजातस्याः कर्कटकराजातस्याः ओम मल्लुभट्टि विक्रमार्क नामदेव तद्धर्वज्ञाः ज्येष्ठा नक्षत्रजातस्याहं वृश्चिकराजातस्यायाम् अथ यजमानस्य सपरिवारस्य शतभिषा नक्षत्रजातस्याः कुम्भराजातस्याः सूर्यविक्रमादित्यनामदेवत्य तद्धर्वज्ञाः साक्षी नामदेवत्याः शतभिषा नक्षत्रजातस्याः कुम्भराजातस्यायां सहेन्द्रविक्रमादित्यनामदेवत्याः अथ यजमानस्य क्षेमस्थैर्यधैर्य विजयवीर्य अभयायुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थकाममोक्षचतुर्विधार्थ फलपुरुषार्थसिद्ध्यर्थं महंगाले महासरस्वती महालक्ष्मी संपूर्णानुग्रह कटाक्षफलप्रदादिद्वारजमानस्य राजश्यामल देवता संपूर्ण अनुग्रह कटाक्षफलसिद्ध्यर्थं निर्विघ्नेन फलसमाप्त्यर्थं महागणपति प्रार्थना पूर्वक नमस्कार कुर्यात् वक्रतुण्ड महाकाय सूर्यकोटिसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा महागणपति देवताभ्यो नमः ओम महंगाले महासरस्वती महालक्ष्मी देवताभ्यो नमः जातवेद शरत्परजय दुर्गाणि विश्वानावे वसन्तं दुर्गादिग्नि रामग्रीवनामसलाद्वलन्तीं वैरोधिनीं दुर्गां देवीं शरणमहं प्रपद्ये सुधरधिधरसे नमः अग्ने त्वं पालयानुभ्यो अस्मान् वस्तिभिरेदु दुर्गाणि विश्वा पूज्य पृथ्वी बहुलान भुर्वी भवातोगायत लक्ष्मीं क्षीरसमुद्रनाथतनयां श्रीरङ्गनामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदेवाङ्कुरां महङ्गाळि महासरस्वति महालक्ष्मी देवताभ्यो नमो नमः महङ्गाळि महासरस्वति महालक्ष्मी देवताभ्यो नमो नमः आनन्दमङ्गलवाणीराज दीपं नन्दरजयामि हरि ओम सर्वमंगलमांगल्ये शिवे शुद्धाजवलीयं नमर्पयामि नमस्करोमि अक्षां धारयामि शुद्धाजवलीयं नमर्पयामि नमस्करोमि कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् ओम महंगाळि महासरस्वती महालक्ष्मी अनुग्रह कटाक्षफल प्रसादिद्वारा मनोवांछा फलप्रसाद सिद्धिरस्तु ओम भद्रं कर्णेन शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्तुतान्तस्तनोभिः विषेमदेवयतं ददायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्योरिष्टवेदिः स्वस्ति नो बृहस्पतिर्ददातु ओम शान्तिः शतमानं भवति शताय पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति राजश्यामला देवी अनुग्रह प्रसादित सकल कार्य दिग्विजय प्राप्ति सिद्धिरस्तु विजय प्राप्तिरस्तु तदा।